रामाय शाश्वत सुविस्तृत षड्गुणाय सर्वेश्वराय बलवीर्य महानवाय नत्वा लिलंगेषु अर्णवमुत्पपाद निष्पीड्यतं गिरिवरं पवनस्य सूनुः चुक्षोपवारिधिरनुप्रययौ च शीघ्रं यादोगणैः सह तदीयबलाभिकृष्टः वृक्षाक्षपर्वतगता पवनेन पूर्वं चित्तोर्णवे गिरुदागमदस्य हेतो श्यालोहरस्य गिरिपक्षविनाशकाले क्षिप्तोर्णवे समरुतोर्वरितात्मपक्षः ऐमो गिरिः पवनजस्य तु विश्रमार्थम् उद्भिद्य वारिधिमवद अनेकशानुः नैवात्र विश्रमणमेच्छत विश्रमोऽसौ निःसीमपौरुषबलस्य कुतः श्रमोऽस्य आश्लिष्य पर्वतवरं सतदर्श गच्छन् दैवैस्तु नागजननीं प्रहितां वरेण जिज्ञासुभिर्निजबलं तव भक्षमेतु यद्यत्त्वमिच्छसि ददिष्ट्यपरोदितायाः आस्यं प्रविश्य सपदि प्रविनिःसृतोऽस्मात् देवानन्दयुता स्वतमेषु रक्षन् दृष्ट्वा सुरप्रणयितां बलमस्य चोग्रं देवा प्रदुष्टुरमुं सुबनोऽभिवृष्ट्या तैराद्रितः पुनरसो वियतैव गच्छन् छायागृहं प्रतिदिदर्श च सिंहिका सिंहिकाख्यं लङ्कावनाय सकलस्य च निग्रहे स्या सामत्यमप्रतिहतं प्रददौ विधाता छायामवाक्षिपदसौ पवनात्मजस्य सोऽस्या शरीरमनुविश्य बिभेद चाशु निःसीममात्मबलमित्यनुदर्शयानो हत्वैव तामपि विधातृवराभिगुप्तां लम्बे सलम्बशिखरे निपपादलङ्का प्राकाररूपकिरावत सञ्चुकोच भूत्वा बिडालसमितो निशितां पुरीं च प्राप्स्यन्ददर्श निजरूपवतीं सलङ्कां रुद्धो नयाश्वद विजित्य च तां स्वमुष्टि ष्टां तयानुमत एव विवेशलङ्कां मार्गमानो बहिष्टान्तः सोऽशोकवणिक सोऽशोकवणिकातले ददर्श शिंशुभा वृक्षमूलस्थितरमाकृतिं नरलोकविडम्बस्य जान रामस्य हृद्गतं तस्य चेष्टानुसारेण कृत्वा चेष्टा च संविदं तादृक्चेष्टा समेताया अङ्गुलीयमदा ततः सीताया यानि चैवासन्नाकृते स्तानि सर्वशः भूषणानि द्विधा भूत्वा तान्येवासन् तथैव च अथ चूडामणिं दिव्यं दातुं रामाय साधतौ यद्यप् एतं न पश्यन्ति निशाचरगणास्तु ते त्रिलोकश्चारिणः सर्वे पश्यन् ऋषये एव च तेषां विडम्बनाय एव दैत्यानां वञ्चनाय च पश्यतां कलिमुख्यानां विडम्बोऽयं कृतो भवेत् कृत्या कार्यमिदं सर्वं विचङ्गपवनात्मजः आत्मा विष्करणे चित्तं चक्रे मतिमताम्बरः अथ वनमखिलं तद्रावणस्यावलम्ब्य चितिरुहमिममेकं वर्जयद्वाशु वीरः रजनिचरविनाशं काङ्क्षमानोदिवेलं मुहुरतिरवणादितोरणं चारुरोह अथाशृणोत्तशाननः कपीन्द्रचेष्टितं परं दिदेश किङ्करान् बहून् कपिर्निगह्यतामिति समस्तसो विमित्यवो वरादरस्य किङ्करा समासदन्महाबलं सुरान्तरात्मनं गजम् अशीतिकोटियूतपं पुरःसराष्टकायुतम् अनेकहेति सङ्कुलं कपीन्द्रमावृणोद्बलम् समावृतस्ततायुधैः सताटितश्च तेर्भृशं चकारतां समस्तश
तलप्रहारचूर्णितान् पुनश्च मन्त्रिपुत्रकान् च रावणप्रचोदितान् ममर्दसप्तपर्वत प्रभान्वराभिरक्षितान् बलाग्रगामिनस्तथा स सर्ववाक्सुगर्वितम् निहत्य सर्वरक्षसान् तृतीयभागमक्षिणोत् अनुपमं हरेर्बलं निशम् निशम्य राक्षसाधिपः कुमारमक्षमात्मनः समं सुतं नियोजयत् स सर्वलोकसाक्षिणः सुतं शरैर्ववर्षः शितैर्वरास्त्रमन्त्रितैर्रचैनमव्यचालयत् समण्डमध्यकासुतं समीक्ष रावणोपमं तृतीय एष चांशको बलस्य हृत्य चिन्तयत् निदार्य एव रावणः स राघवायनान्यत यदीन्द्रचिन्मया हतो न चास्य शक्तिरीक्ष्यते अतस्तयो समोमय द्वितीय एष हन्यते विचार्य चैवमाश्रुतं पदो प्रगृह्य पुप्लुवे स चक्रवद्भ्रमातुरं विदाय रावणात्मजम् अबोधयद्धरातले क्षणेन मारुतीतनुः विचूर्णिते धरातले निजे सुते स रावणः निशम्य शोकतापितस्तदग्रजं समादिशद् अतेन्द्रजिन्महाशरैर्वरास्त्रसम्प्रयोजितै ततक्षवानरोत्तमं न चाशगद्विचालने अतास्त्रमुत्तमं विधेर्युयोज सर्वदुःसहं स तेन ताडितो हरिर्यचिन्तयन् निराकुलः मया वराभिलङ्घिता ह्यनेन कशः स्वयं क्षणेन कशः स्वयं भुवः समाननीय एव मे ततोऽत्र मानयाम्यहम् इमे च कुर्यरत्र किं प्रहृष्ट रक्षसाङ्गना इतिह लक्षमेव मे स रावणश्च दृश्यते इदं समीक्ष बद्धवत् स्थितुं कपीन्द्रमाश्रुते बबन्धुरण्यपाशके जगाम शस्त्रमस्य तत् अतः प्रहृह्य तं कपिं समीपमानयांशते निचाचरेश्वरस्य तं स्वपृष्टवंश्च रावणः कपे कुतोऽसि कस्य वा किमर्थमीदृशं कृतम् इति तस्य चावतत् प्रणम्य रामवीश्वरम् अवैहि दूतमागतं दुरन्तविक्रमस्य मां रघुत्तमस्य मारुतिं कुलक्षयेतवेश्वरं न चेत् प्रदास्यसि त्वरं रघुत्तमप्रियं सदा स पुत्रमित्रबान्धवो विनाशमाशु यास्यसि न रामबाणधारणे विरञ्चि सर्वपूर्वका किमत्वमल्कसारकः प्रकोपितस्य तस्य कपुरस्थितौ क्षमो भवेत् सुरासुरोरगादिके जगत्य चिन्त्य कर्मणः इति देवदोद्यतं न्यवारयद्विभीषणः स पुच्छदागकर्मणि न्ययोजयन्निशाचरान् अतास्य वस्त्रसञ्चयैः पिधाय पुच्छमग्नये ददोद्दधाननस्य तत् मरुत्सुको उताशनः ममर्ष सर्वचेष्टितं स राक्षसं निरामयः बलोदतश्च कौतुकात् प्रदग्धुमेव तां पुरीं दधाः चाकिलां पुरीं स्वपुच्छगेन वह्निना कृतिस्तु विश्वकर्मणोऽप्यदह्य तस्य तेजसा सुवर्णरत्नकारितां स राक्षसोत्तमैः सह प्रदह्य सर्वशः पुरीं मुदान्विदो जगर्ज च स रावणं स पुत्रकम् ोपमं विदाय च तयो प्रविश्य प्रपश्यतो पुरीं विदाय भस्मसाध्ययो विलङ्घ्यचार्णवं पुनः स्वजातिभिः प्रपूजित प्रभक्ष्यवानरेषि दुर्मधुप्रभं स मे इवान् रामं सुरेश्वरमगण्यगुणाभिरामं सम्प्राप्य सर्वकपिवीरवरैः समीता
Chudamanim pavanajaha padayonidaya sarvangakai pranatimasya chakara bhaktya. Namo pinanya danudatum amushayogyam atyanta bhakti paridasya vilakshake vilakshakinchitu swatma pradhanamadikam pavanatmajasya guruvan samashni padamum paramabhidushtaha. Shri Krishna Purmasthu.